गणानां त्वा गणपतिगुं हवामहे कविं कवीनां मुभमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदानः शृण्वन्नोतिभिः सेदसादनं प्रणो देवी सरस्वती वाचभिर्वाजिनीवती धीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां इन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गावष्टं पुरुषाणहम् आधप्रबोधिनीं श्रियं देवी मुहुःपये श्रीर्महादेवी जशदाम् आं सोऽस्मितां हिरण्यप्राकारां आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां दामिवो पद्मये श्रियं सन्ध्यां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टावतारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णे तमसोऽसि जातो वनस्पतित्वं वृक्षोदबिल्वः तस्य फलानि तपसानुदन्तमायान्तराख्या आख्या अलक्ष्मीः उपैतु मां देवसः कीर्तिश्च मणिना सह प्रातुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमध्यं ददातु मे श्रुतिवासामलां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् बुद्धिं च सर्वान्युन्नतभिग्रहात् दुराधश्यामित्यपुष्ठां सरेषिणीम् ईश्वरेकं सर्वभूतानां तामिवो पद्मये श्रियम् मनसः काममाकोचम् वाचः सत्यमशीमहि पशूनां रूपमन्नश्च महिषीर्षयतां यशः कर्दमेन प्रजा भूता महि सम्भवकर्दमां श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपश्रुतन्तु सग्धाने चिक्लुत्वसमे गृहत् निशदेवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो आवह आर्द्रां जष्करिणीं यष्टिं सुवर्णाभेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो आवह महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् यस्य च प्रयतो भूत्वा जुहुयादाद्यमन्महं यः पञ्चदशर्थ श्रीकामा आसततं जपेत् पद्माने पद्मौलो पद्माक्षी पद्मसम्भवे ब्रह्माभजस्य पद्माक्षी हेन सौख्यं लभाम्यहम् अश्वधाहि गौधाहि धनधाहि महाधने धनमे दुष्टतां देवी सर्वकामाक्षदेहि मे पुत्रपौत्रं धनं धान्यं मस्तक्ष्यादिगमृतं जानां भवसि माता आयुष्मन्तं करोतु माम् धनमग्निर्धनं वायुः धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनते सोमं पिबत वृत्रः सोमं धनस्य सोमं ददातु सोमिनः तत्क्रोधो न च मात्सर्यं नमो भोलाशिभावतिः अवन्तकृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्थदः दर्शन्तु ते विभावरी दिवो अभ्रस्य वदतः रोहन्तु सर्वबीजान्यवब्रह्मदिवोदिः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मामहि सन्निधस्त्वा या सा पद्मासनस्था विपुलकटित्री पद्मपुत्राय दाक्षी गम्भीरावर्तनाभिस्तरभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्येगजेन्द्रियस्नापिता हे मुकुम्भै नित्यं सा पद्महस्था भवतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीर्षेरसमुद्रराजधनयां श्रीरङ्गसामेश्वरीं नासीभूतसमस्तदेवनितां लोकैकदीपां कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिधां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीर्सरस्वते जयलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा कराङ्कुशोभासमभेदमुद्रां करैवहन्ति कमलासनस्तां कालार्ककोटिप्रतिभां त्रिनेत्रां मदिहमाद्यां जगदीश्वरीं त्वां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते सरसिदनिलये सरोजहस्ते कमलतरासुगन्धमा आल्यशोभे भगवति हैवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं
विष्णुपत्ने क्षमादेवी माधवी माधवप्रियं विष्णोः प्रियसखि देवी नामान्यञ्च्युतवल्लभं महादेवी च विद्महे विष्णुपत्नेश्च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ जातवेदसे सुनभावसो मम राजितः दिवेदः दुर्गानि विश्वानामेव सिन्धुं दुरितात्यग्निः कामग्निवर्णां तपसा ज्वलन्ते मयि रोचनीं कर्मफले दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः। अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिर्दुर्गानि विश्वा ओश्च पृथिवी बहुलानो उर्वे भवातोकायतनया यशयोः विश्वाणि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिपर्षिः अग्नेयत्रिवन्मनसा गणानोः अस्माकं बोध्यविदातनूनां प्रदनाजितगुं सहमानमुग्रमग्निगुं भुवेम परमात्सतस्तात् करः परिषदे दुर्गानि विश्वासा मध्येवो अतिदुरितात्यग्ने रत्नोषिकमीढ्योद्भरेषु धनाच्चहोदारुभ्यश्चस्य वाञ्छा आग्नेर्धनवं विप्रयस्वास्मभ्यं च सौभगमायितस्व गोभिर्जुष्टमहि जोनिषिक्तं तवेहेन्द्रविष्णोरणसञ्चरेम आकस्य विष्णोऽपि संवसानो वैष्णवें लोकहेमादयन्ताम् आत्यायनाय विद्महे धीमहि तन्नो दुर्गे प्रचोदयात्। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः हरेण नाकं निहितं गुहायां बिभ्राजते दध्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्थादन्यासयोगात् हृदयः शुद्धसत्त्वाः ते ब्रह्मलोके सुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे दक्षं विभावं परमेश्वबोधं यत्पुण्डरीकं प्राविदघ्रं गगनं विशोकस्तस्मिन् यथन्तस्तदुपादितव्यं यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परस्वमहेश्वरः। ॐ सहना भवतु सहनो भुनक्तु सह दीर्घं करवावहै एतस्मिन्नावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। हरि ओम। गणेश शरणं शरणं गणेश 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 साईश शरणं शरणं साईश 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 गणेश शरणं शरणं गणेश गणेश शरणं शरणं गणेश गणेश शरणं शरणं गणेश गणेश शरणं शरणं गणेश
भक्ति चढ़े दरबार, अब तो शुरुआत हमारी कर दो बेड़ा पार। समस्तलोका सुखिनो भवन्तु, समस्तलोका सुखिनो भवन्तु। शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की।